गुरुभ्यो नमः श्रीमद्भगवद्गीता पदमूडव अध्यायं क्षेत्रक्षेत्रज्ञविभागयोगम् इरवैनाल्कवश्लोकम् य एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते ఈ విధముగా పరమాత్మ జీవాత్మ భౌతిక ప్రకృతి మరియు ప్రకృతి త్రిగుణముల గురించి యథార్థమును అర్థం చేసుకుంటారో వారికి పునర్జన్మ ఉండదు వారు అన్ని విధములుగా కర్తవ్య కర్మలను చేయుచున్నను పునర్జన్మ నుండి విముక్తి చేయబడతారు పురుషం పురుషం य वेत्ति पुरुषं य एवं वेत्तिपुरुषं प्रकृतिं च प्रकृतिं च गुणैः गुणैः सः सः प्रकृतिं च गुणैः सः प्रकृतिं च गुणैः सः य एवं वेत्तिपुरुषं प्रकृतिं च गुणैः सः य एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह सर्वथा सर्वथा वर्तमानोऽपि वर्तमानोऽपि सर्वथा वर्तमानोऽपि सर्वथा वर्तमानोऽपि न स न स भूयोऽभिजायते भूयोऽभिजायते न स भूयोऽभिजायते न स भूयोऽभिजायते सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते य एवं य एवं वेत्ति वेत्ति पुरुषं पुरुषं य एवं वेत्ति पुरुषं य एवं वेत्ति पुरुषं प्रकृतिं च प्रकृतिं च गुणैः गुणैः सह सः प्रकृतिं च गुणैः सह प्रकृतिं च सह य एवं पुरुषं प्रकृतिं च गुणैः सह य एवं पुरुषं प्रकृतिं च गुणैः सह सर्वथा सर्वथा वर्तमानोऽपि वर्तमानोऽपि सर्वथा वर्तमानोऽपि सर्वथा वर्तमानोऽपि न स न स भूयोऽभिजायते भूयोऽभिजायते <zads> न स भूयोऽभिजायते <भुएो> न <zads> स भूयोऽभिजायते सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते सर्वथा वर्तमानोऽपि न भूयोऽभिजायते य एवं पुरुषम् य एवं पुरुषम् प्रकृतिं च गुणैः सह प्रकृति च गुणैः सह सर्वथा वर्तमानोऽपि सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते न स भूयोऽभिजायते य एवं वेत्तिपुरुषम् य एवं वेत्तिपुरुषम् प्रकृतिं च गुणैः सह प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते न स भूयोऽभिजायते य एवं वेत्ति पुरुषम् गुणैः सह य एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते य एवम् पुरुषं प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते सर्वथा वर्तमानोऽपि न स भूयो भि जायते या एवम वेत्ति पुरुषं प्रकृतिंचगुणैः सह सर्वथा वर्तमानोपि न स भूयो भि जायते वेत्ति पुरुषं प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते य एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सः सर्वथा वर्तमानोऽपि ना सभुयो जायते य एवं पुरुषं प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि न स भूयोभिजायते य एवं पुरुषं प्रकृतिं च गुणैः सह य एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि न स भूयोभिजायते य एवं पुरुषं प्रकृतिं च गुणैः सह य एवं वेत्तिपुरुषम् प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि न स भूयोभिजायते सर्वथानोऽपि न स <tell noise> य एवं प्रकृतिं च गुणैः य एवं पुरुषं प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि न स सर्वथा सर्वथानोऽपि न स भूयोते य एवं प्रकृतिं च गुणैः सह न स भूयोऽभिजायते य एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते य एवं पुरुषं प्रकृतिं च गुणैः सहोऽपि न एवं प्रकृतिं च गुणैः सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते य एवं वेत्तिपुरुषं प्रकृतिं च गुणैः सहयोते य एवं वेत्तिपुरुषं प्रकृतिं च गुणैः सः सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते

य एवम् वेत्ति पुरुषं प्रकृतिम् च गुणैः सह सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते सर्वं श्रीकृष्णार्पणमस्तु